श्री गणेशाय नमः। ओम नमः शिवाय। श्रूयतां भोडिसि श्रेष्ठ येन तुष्टो महेश्वरः तदहं कथयाम्यद्य सेवं नाम सहस्रकं। शिवो हरो मृजो रुद्रः पुष्करः पुष्पलोचनः अर्थिगम्यः सदाचारः सर्वः शम्भुर्महेश्वरः। चन्द्रापीठश्चन्द्रमौलिर्विश्वं विश्वम्भरेश्वरः वेदान्तसार सदोहः कपाली नीललोहितः ध्यानाधारो अपरिच्छेदो गौरीभर्ता गणेश अष्टमूर्तिर्विश्वमूर्तिर्स्त्रीवर्ग स्वर्ग साधना ज्ञानगम्यो दृढप्रज्ञो देवदेव स्त्रीलोचनः वामदेवो महादेवः पटुः परिवृढो दृढः विश्वरूपो विरूपाक्षो वागीशः शुचिसत्तमः सर्वप्रमाण संवादी वृषांको वृषवाहनः ईशः पिनाकी खट्वांगी चित्रवेशश्चिरन्तनः तमोहरो महायोगी गोप्ता ब्रह्मा चतुर्जटिः कालकालः कृतिवासः शुभगः प्रणवात्मकः उन्नग्रह पुरुषोजुष्यो दुर्वासः पुरुषासनः दिव्यायुधः अस्कन्ध गुरुः परमेष्ठी परात्परः अनादिमध्यनिधनो गिरिशो गिरिजाधवः कुबेरबन्धुः श्रीकण्ठो लोकवर्णोत्तमो मृदुः समाधिवेदः कोदण्डी नीलकण्ठः परस्वधी विशालाक्षो मृगव्याधः सुरेशः सूर्यतापनः धर्मधाम क्षमाक्षेत्रं भगवान् भगनेत्रभितः उग्रः पशुपति अस्ताक्षर्य प्रिय भक्तः परम तपः दाता दया करो दक्षः कपर्दी काम वासनः श्मशान नीलयः सूक्ष्मः श्मशानस्थो महेश्वरः लोककर्ता मृगपतिर्महाकर्ता महोषधि उत्तरो गोप्तिर्गोप्ता ज्ञानगम्यः पुरातनः नीतिः सुनीतिः शुद्धात्मा सोमः सोमरतः सुखी सोमपो अमृतपः सौम्यो महातेजा महायुतिः तेजोमयो अमृतमयो अन्यमयश्च सुधापति अज्ञात शत्रुरालोकः संभाव्यो हव्यवाहनः लोककरो वेदकरः सूत्रकारः सनातनः महर्षि कपिलाचार्यो विश्वदीप्ति स्त्रीलोचनः पिनाकपाणिर्भूदेवः स्वस्तितः स्वस्तिकृतसुधि धात्रिधामा धामकरः सर्वगः सर्वगोचरः ब्रह्मसृग विश्वसृक्सर्गः कर्णिकार प्रियः कविः शाखो विशाखो गोशाखः शिवोऽभिषगनुत्तमः गंगाप्लवोदको भव्यः पुष्कलः अस्तपतिः स्थिरः विजितात्मा विधेयात्मा भूतवाहन सारथि सगनो गणकायश्च सुकीर्तिश्छिन्न संशयः कामदेवः कामपालो भस्माद्धूलित विग्रहः भस्मप्रियो भस्मसायी कामी कान्तः कृतागमः समावर्तो अनिवृतात्मा धर्मपुञ्जः सदाशिवः अकल्मश्चतुर्बाहुर्दुरावासो दुरासदः दुर्लभो दुर्गमो दुर्गः सर्वायुधविशारदः अध्यात्मयोगनीलयः सुतन्तु अस्तन्तु वर्धनः शुभांगो लोकसारंगो जगदीशो जनार्दनः भस्मशुद्धीकरो मेरु रोजस्वी शुद्ध विग्रहः साध्यः साधु साध्यश्च भृत्यमर्कटरूपधृकः हिरण्यरेतः पौराणो रिपुजीवहरो बलि महाहृदो महागर्तः सिद्धवृन्दारवन्दितः व्याघ्रः चर्माम्बरो व्याली महाभूतो महानिधि अमृतासो अमृतवपुः पंचजन्यः प्रभञ्जनः पंचविंशति तत्त्वस्थः पारिजातः परावरः सुलभः सुव्रतः सुरो ब्रह्मवेद निधिर्निधिः वर्णाश्रम गुरुर्वर्णी शत्रुजिच्छत्रुतापनः आश्रमः छपनः क्षामो ज्ञानवान् जलेश्वरः प्रमाणभूतो दुर्गेय सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो गुणराशिर्गुणाकरः सत्यपरो अदीनो धर्मांगो धर्म साधन अनंत दृष्टिरानंदो दंडो दमिता दमः अभिवाद्यो महामायो विश्वकर्म विशारद इतरागो विनीतात्मा तपस्वी भूत भावनः उन्मत्त वेशः प्रच्छन्नो जित कामो अजित प्रियः कल्याण प्रकृतिः कल्पः सर्वलोक प्रजापति तरस्वी तारको धीमान् प्रधानः प्रभुरव्ययः लोकपालो अंतर्हितात्मा कल्पाधिकं लेक्षण
विलोचनः वेदशास्त्रार्थ तत्त्वज्ञो अनियमो नियताश्रयः चन्द्रः सूर्यः शनिः केतुर्वराङ्गो विद्रुंशभिः भक्तिवस्य परब्रह्म मृगवानार्पणो अनघः अत्रित्रयालयः कान्तः परमात्मा जगद्गुरुः सर्वकर्मालयस्तुष्टो मङ्गल्यो मङ्गलावृतः महातपः दीर्घतपः अस्थविष्ठः अस्थविरो ध्रुवः अह संवत्सरो व्याप्तिः प्रमाणं परमं तपः संवत्सरकरो मंत्र प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धो महारेता महाबलः योगी योग्यो महातेजः सिद्धि सर्वादिरग्रहः वसुर्वसुमनः सत्यः सर्वपापहरो हरः सुकीर्ति शोभनः श्रीमान् वेदांगो वेद विन्मुनिः भ्राजिष्णुर्भोजनं भोक्ता लोकनाथो दुराधरः अमृतः शाश्वतः शान्तो बाणहस्तः प्रतापवान् कमण्डलूधरो धन्वी अवाङ्गमनसगोचरः अतीन्द्रियो महामायः सर्वावासश्चतुष्पथः कालयोगी महानादो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो भूतचारी पुरन्दरः निशाचरः प्रेतचारी महाशक्तिर्महायुतिः अनिर्देश्य वपुः श्रीमान् सर्वाचार्य मनोगतिः बहुश्रुतो अमहामायो नियतात्मा ध्रुवो अध्रुवः ओजस्तेजो युतिधरो जनकः सर्वशासनः नृत्यप्रियो नित्यनृत्यः प्रकाशात्मा प्रकाशकः अस्पष्टाक्षरो बुद्धो मन्त्रः समानः सारसम्पल्वः युगादि कृदुगावर्तो गम्भीरो वृषवाहनः इष्टो अविशिष्टः शिष्टेष्टः सुलभः सारशोधनः तीर्थरूपस्तीर्थनामा तीर्थदृश्यस्तु तीर्थदः अपां निधिर्धिष्ठानं दुर्जयो जयकालवितः प्रतिष्ठितः प्रमाणज्ञो हिरण्यकवचो हरि विमोचनः सुरगणो विद्येशो बिन्दु संश्रयः बालरूपो अबलोन्मत्तो अविकर्ता गहनो गुहः करणं कारणं कर्ता सर्वबन्ध विमोचनः व्यवसायो व्यवस्थानः अस्थानदो जगदादिजः गुरुदो ललितो अभेदो भावात्मा आत्मनि संस्थितः वीरेश्वरो वीरभद्रो वीरासन् विधिर्विराट् वीरचूडामणिर्वेद चिदानन्दो नदीधरः आज्ञाधार स्त्रीशूली च शिपिविष्टः शिवालयः बालखिल्यो महाचाप स्तिग्मांसुर्बधिरः खगः अभिरामः सुसर्णः सुब्रह्मण्यः सुधापतिः मधवान् कौशिको गोमान् वीरामः सर्वसाधनः ललाटाक्षो विश्वदेहः सारः संसारचक्रभृतः अमोघदण्डो मध्यस्थो हिरण्यो ब्रह्मवर्चसी परमार्थपरो मायी सम्बरो व्याघ्रलोचनः रुचिर्विरञ्चिः सर्वबन्धुर्वाचस्पतिर्हर्पतिः रविविरोचनः अस्कन्दः शास्तावेव स्वतो यमः युक्तिरुन्नत कीर्तिश्च सानुरागः परं जयः कैलासाधिपतिः कान्तः सवितारविलोचनः विद्वतमो वीतभयो विश्वभर्ता निवारितः नित्यो नियतकल्याणः पुण्यश्रवणकीर्तनः दूरश्रवा विश्वसहो ध्येयो दुःस्वप्ननाशनः उत्तारणो दुष्कृतिः विज्ञेयो दुस्सहो अभवः अनादिर्भूर्भुवो लक्ष्मी किरीटी त्रिदशाधिपः विश्वगोप्ता विश्वकर्ता सुवीरो रुचिराङ्गदः जननो जनजन्मादि प्रीतिमानीति मानधवः वसिष्ठः कश्यपो भानुर्भीमो भीमपराक्रमः रणवः सत्पथाचारी महाकोशो महाधनः जन्माधिपो महादेवः सकलागम पारगः तत्त्वं तत्त्वविदेकात्मा विभुर्विश्वविभूषणः ऋषिर्ब्राह्मणः ऐश्वर्य जन्म मृत्यु जरातिगः पञ्चयज्ञसमुत्पत्तिर्विश्वेशो विमलोदयः आत्मयोनिर्नादन्तो वत्सलो भक्तलोकधृक् गायत्री वल्लभ प्रांशुर्विश्वावासः प्रभाकरः शिशुगिरिरतः सम्राट् सुसेन सुरशत्रुः अमोघो अरिष्टनेमिश्च कुमुदो विगतज्वरः स्वयं ज्योतिरस्तनुज्योतिरात्मज्योतिरचञ्चलः पिङ्गलः कपिलश्मश्रुर्भालनेत्रस्त्रयितनुः ज्ञानस्कन्दो महानीतिर्विश्वोत्पत्तिरुपल्लवः भगो विवस्वानादित्यो योगपारो दिवस्पतिः कल्याणगुणनामा च पापः पुण्यदर्शनः उदारकीर्तिरुद्योगी सद्योगी सदसन्मयः नक्षत्रमाली नागेशः स्वाधिष्ठानपदाश्रयः पवित्रः पापहारी च मणिपुरो न भोगति हृत्पुण्डरीकमासीनः शक्रः शान्तो वृषाकपिः उष्णो गृहपतिः कृष्णः समर्थो अनर्थनाशनः अधर्मशत्रुरज्ञेय पुरुहूतः पुरुश्रुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः जगद्विदेशी सुगतः कुमारः कुशलागमः हिरण्यवर्णो ज्योतिष
ज्योतिष्मानाभूतरतो ध्वनिः अरागो नयनाध्यक्षो विश्वामित्रो धनेश्वरः ब्रह्म ज्योतिर्वसुधामा महाज्योतिरनुत्तमः मातामहो मातरिस्वानभस्वानागहार्द्रिका पुलस्त्यः पुलहो अगस्त्यो जातुकर्ण्यः पराशरः निरावरनि निर्वारो वैरञ्चो विष्टरस्रवः आत्मभूरनिरुद्धो अत्रिर्ज्ञानमूर्तिर्महायसः लोकवीराग्रनिर्वीरश्चण्डः सत्यपराक्रमः व्यालाकल्पो महाकल्पः कल्पवृक्षः कलाधरः अलङ्करिष्णुर्चलो रोचिष्णुर्विक्रमोन्नतः आयुःशब्दपतिर्वेगी प्लवनः शिखिसारथि असंसृष्टो अतिथिः शक्र प्रमाथि पादपासनः वसुस्रवाः व्यवाः प्रतप्तो विश्वभोजनः जप्यो जरादिस्मनो लोहितात्मा तनूनपात् बृहदस्वो नभो योनि सुप्रतीकस्तमिस्रः निदाघस्तपनो मेघः स्वक्षः परपुरं जयः सुखानीलः सुनिष्पन्नः सुरभिः शिशिरात्मकः वसन्तो माधवो ग्रीष्मो नभस्यो बीजवाहनः अंगिरा गुरुरात्रेयो विमलो विश्ववाहनः पावनः सुमितिर्विद्वांस्त्रैविद्यो वरवाहनः मनो बुद्धिरहंकारः क्षेत्रज्ञः क्षेत्रपालकः जमदग् निर्बल निधिर्विगालो विश्वगालवः अघोरो अनुत्तरो यज्ञः श्रेष्ठो निःश्रेयस्प्रदः सेलो गगनकुन्दाभो दानवारी अरिन्दमः रजनीजनकश्चारुर्निशल्यो लोकशल्यधृक चतुर्वेदश्चतुर्भावश्चतुरश्चतुर्प्रियः आम्नायो अथ सामाम्नायस्तीर्थदेव शिवालयः बहुरूपो महारूपः सर्वरूपश्चराचरः न्यायनिर्मायको न्यायी न्यायगम्यो निरञ्जनः सहस्रमूर्धा देवेन्द्रः सर्वशस्त्रप्रभञ्जनः मुण्डो विरूपो विक्रान्तो दण्डी दन्तो गुणोत्तमः पिङ्गलाक्षो जनाध्यक्षो नीलग्रीवो निरामयः सहस्रबाहुः सर्वेशः शरण्यः सर्वलोकधृक् पद्मासनः परं ज्योतिः पारम्पर्यफलप्रदः पद्मगर्भो महागर्भो विश्वगर्भो विचक्षणः परावरज्ञो वरदो वरेण्यश्च महास्वनः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामित्रो देवासुरमहेश्वरः देवासुरेश्वरो दिव्यो देवासुरमहाश्रयः देवदेवमयो अचिन्त्यो देवदेवात्मसम्भवः तद्यो नीडसुरव्याघ्रो देवसिंहो दिवाकरः विबुधाग्र च श्रेष्ठः सर्वदेवोत्तमोत्तमः शिवज्ञानरतः श्रीमान् शेखी श्रीपर्वतप्रियः वज्रहस्तः सिद्धखड्गो नरसिंहनिपातनः ब्रह्मचारी लोकचारी धर्मचारी धनाधिपः नन्दी नन्दीश्वरो अनन्तो नग्नव्रतधरः शुचि लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावः स्वधर्मा स्वर्गतः स्वर्गस्वरः स्वरमयस्वनः बाणाध्यक्षो बीजकर्ता धर्म संभवः दम्भो अलोभो अर्थविच्छम्भु सर्वभूतमहेश्वरः श्मशाननीलियस्त्रक्षः सेतुर्प्रतिमाकृतिः लोकोत्तरस्फुटालोकस्त्रयम्बको नागभूषणः अन्धकारिर्मखद्वेषी विष्णुकन्धर्पातनः हीनदोषो अक्षयगुणो दक्षारिः पूषदन्तभितः धुर्जटिः खण्डपरशुः सकलो निष्कलो अनघ अकालः सकलाधारः पाण्डुराभो मृजो नटः पूर्णः पुरयिता पुण्यः सुकुमारः सुलोचनः सामगेयप्रियो अक्रूरः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो जटिलो जीवितेश्वरः जीवितान्तकरो नित्यो वसुरेता वसुप्रदः सद्गतिः सत्कीर्तिः सिद्धिः सज्जातिः खलकण्टकः कलाधरो महाकालभूतः सत्यपरायणः लोकलावण्यकर्ता च लोकोत्तरसुखालयः चन्द्रसञ्जीवनः शास्ता लोकगूढो महाधिपः लोकबन्धुर्लोकनाथः कृतज्ञः कीर्तिभूषणः अनपायो अक्षरः कान्तः सर्वशस्त्रभृताम्बरः तेजोमयो युतिधरो लोकानामग्रनीरनुः शुचिस्मितः प्रसन्नात्मा दुर्जेयो दुरतिक्रमः ज्योतिर्मयो जगन्नाथो निराकारो जलेश्वरः तुम्बवीनो महाकोपो विशोकः शोकनाशनः त्रिलोकपस्त्रिलोकेशः सर्वशुद्धिरधोक्षजः अव्यक्तलक्षणो देवो व्यक्ताव्यक्तो विशाम्पतिः वर्षीलो वरगुणः सारो मानधनोमयः ब्रह्मा विष्णुः प्रजापालो हंसो हंसागतिर्वयः वेधा विधाता धाता च स्रष्टा हर्ता चतुर्मुखः कैलासशिखिरावासी सर्वावासी सदागतिः हिरण्यगर्भो द्रुहिणो भूतपालो अथ भूपतिः सद्योगी योगविद्योगी वरदो ब्राह्मणप्रियः देवप्रियो देवनाथो देवज्ञो देवचिन्तकः विस्माक्षो विशालाक्षो वृषदो वृषवर्धनः निर्ममो निरहङ्कारो निर्मोहो निरुपद्रवः दर्पः
महादर्पदोद्दीप्तः सर्वर्तु परिवर्तकः सहस्रजित सहस्रार्ची स्निग्ध प्रकृति दक्षिणः भूत भव्य भवन्नाथः प्रभुवो भूतिनाशनः अर्थो अनर्थो महाकोशः परकार्येक पंडितः निष्कंटकः कृतानंदो निर्व्याजो व्याजमर्दनः सत्त्ववान् सात्विकः सत्य कीर्ति स्नेह कृतागमः अकम्पितो गुणग्राही नेकात्मानेक कर्मकृतः सुप्रीतः सुमुखः सूक्ष्मा सुकरो दक्षिणा नीलः नन्दिस्कन्धधरो धुर्यः प्रकटः प्रीतिवर्धनः अपराजितः सर्वसत्त्वो गोविन्दः सत्त्ववाहनः अधृतः स्वधृतः सिद्धः पूतमूर्तिर्यशोधनः वाराह शृंग धृक्शृंगी बलवानेक नायकः श्रुति प्रकाशः श्रुतिमानेक बन्धुरनेक कृतः श्रीवत्सल शिवारम्भः शान्तभद्रः समोयसः भूषयो भूषणो भूतिर्भूतकृद्भूत भावनः अकम्पो भक्तिकायस्तु कालहानीलोहितः सत्यव्रत महात्यागी नित्यशान्तिपरायणः परार्थवृत्तिर्वरदः विरक्तस्तु विशारदः शुभदः शुभकर्ता च शुभनामा शुभ स्वयं अनर्थितो अगुणः साक्षी हायकर्ता कनकप्रभः स्वभावभद्रो मध्यस्थः शत्रुघ्नो विघ्ननाशनः शिखण्डी कवची शूली जटी मुण्डी च कुण्डली अमृत्युः सर्वदृक्सिंहस्तेजो राशिर्महामणि असंख्येयो अप्रमेयात्मा वीर्यवान् वीर्यकोविदः वेदस्यैव वियोगात्मा परावर मुनीश्वरः अनुत्तमो दुराधर्षो मधुरप्रियदर्शनः सुरेशः शरणं सर्वः शब्द ब्रह्म सतां गतिः कालपक्षः कालकालः कङ्कणीकृत वासुकिः महेश्वासो महीभर्ता निष्कलङ्को वृषिङ्खलः द्युमनीयस्तर्निर्धन्यः सिद्धिदः सिद्धिसाधनः विश्वतः संवृतः अस्तुत्यो व्यूढो रस्को महाभुजः सर्वयोनिर्निरातङ्को नरनारायणप्रियः निर्लेपो निष्प्रपञ्चात्मा निर्व्यङ्गो व्यङ्गनाशनः अस्तव्यः अस्तवप्रियः स्तोता व्यासमूर्तिर्निरङ्कुशः निर्वद्यमयोपायो विद्याराशिः रसप्रियः प्रशान्तबुद्धिरक्षुण्णः सङ्ग्रही नित्यसुन्दरः वेयाघ्रधुर्यो धात्रीशः साकल्यः सर्वरीपतिः परमार्थगुरुर्दत्तः सूरिराश्रितवत्सलः सोमो रसज्ञो रसदः सर्वसत्त्वावलम्बनः ॐ नमः शिवाय।